अथ पञ्चदशः सर्गः रावणवधोपायः। मेधावी तु ततो ध्यात्वा स किञ्चिदेदमुत्तरं लब्धा संज्ञस्ततस्तं तु वेदज्ञो नृपमब्रवीत् इष्टिं तेऽहं करिष्यामि पुत्रीयां पुत्रकारणात् अथर्वा शिरसि प्रोक्तैः मन्त्रैः सिद्धां विधानतः ततः प्राक्रमदिष्टं तां पुत्रीयां पुत्रकारणात् जुहावाचाग्नौ तेजस्वी मन्त्रदृष्टेन कर्मणा ततो देवाः स गन्धर्वाः सिद्धाश्चापरमर्षयः भागपरिग्रहार्थं वै समवेता यथाविधि ताः समेत्या यथा न्यायं तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारं ब्रह्माणं वचनं महत् भगवं सत्प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्याच्छासितुं तं न शक्नुमः त्वया तस्मै वरो दत्तः प्रीतेन भगवन् पुरा मानयन्तश्च तं नित्यं सर्वं तस्य क्षमामहे उद्वेजयति लोकां स्त्रीनुच्छ्रितान् द्वेष्टि दुर्मतिः शक्रं त्रिदश राजानां प्रदर्शयितुमिच्छति ऋषीन् यक्षान् स गन्धर्वान् असुरान् ब्राह्मणांस्तथा अतिक्रामति दुर्धर्षो वरदानेन मोहितः नैनं सूर्यः प्रतपति पार्श्वे वाति न मारुतः चलोर्मीमालीं तं दृष्ट्वा समुद्रोऽपि न कम्पते सुमहन्नो भयं तस्माद् राक्षसात् घोरदर्शनात् वधार्थं तस्य भगवन्नुपायं कर्तुमर्हसि एवमुक्तः सुरैः सर्वैः चिन्तयित्वा ततो ब्रवीत् हन्तायं विदितस्तस्य वधोपायो धुरात्मनः तेन गन्धर्वयक्षाणां देवदानवरक्षसाम् अवध्योऽस्मीति वाग्वक्ता तथेत्युक्तं च तन्मया नाकीर्तयदवज्ञाना तद्रक्षो मानुषां सदा तस्मात् सा मानुषाद्वध्यो मृत्युर्नान्योऽस्य विद्यते एतच्छ्रुत्वा प्रियं वाक्यं ब्रह्मणा समुदाहृतं देवमहर्षयः सर्वे प्रहृष्टास्तेव भवंस्तदा एतस्मिन्नन्तरे विष्णुरुपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः ब्रह्मणा च समागम्य तत्र तस्थौ समाहितः तमब्रुवन् सुराः सर्वे समभिष्टूय सनन्ताः त्वां नियोक्ष्यमहे विष्णो लोकानां हितकाम्यया राज्ञो दशरथस्य त्वम् अयोध्याधिपते प्रभोः धर्मज्ञस्यावदानस्य वदान्यस्य महर्षि समतेजसः तस्य भार्यासु तिसृषु श्रीकीर्त्युपमानमासु च विष्णो पुत्रत्वमागच्छा कृत्वात्मानं चतुर्विधं तत्रं त्वं मानुषो भूत्वा प्रवृद्धं लोककण्टकम् अवध्यं दैवतैर्विष्णो समरे जहि रावणं स हि देवान् स गन्धर्वान् सिद्धांशा मुनिसत्तमान् राक्षसो रावणो मुख्यो वीर्येत्सेकेन बाधते ऋषयस्तु ततस्तेन गन्धर्वाप्सरसस्तथा क्रीडन्तो नन्दनवने रौद्रेण किल हिंसिताः वधार्थं वयमायास्तस्य वै मुनिभिः सह सिद्धगन्धर्वयक्षाश्च ततस्त्वं शरणं गताः त्वं गतिः परमा देवा सर्वेषां नः परन्तप वधाया देवशत्रूणां नृणां लोके मनः कुरु एवमुक्तस्तु देवेशो विष्णुस्त्रिदशपुङ्गवः पितामहपुरोगांस्तान् सर्वलोकनमस्कृतः अब्रवीत् त्रिदशान् सर्वान् समेतान् धर्मसंहितान् भयं त्यजत भद्रं वो हितार्थं युधि रावणं सपुत्रपौत्रं सामत्यं समित्रज्ञातिबान्धवं हत्वा क्रूरं दुरात्मानं देवर्षीणां भयावहं दशवर्षसहस्राणि दशवर्षशतानि च वत्स्यामि मानुषे लोके पालयन् पृथिवीमिमाम् एवं दत्त्वा वरं देवो देवानां विष्णुरात्मवान्
मानुष्ये चिन्तयामासा जन्मभूमिमथात्मनः ततः पद्मपलाशाक्षः कृत्वात्मानं चतुर्विधं पितरं रोचयामासा तदा दशरथं नृपं ततो देवर्षिगन्धर्वाः सरुद्राः सप्सरो गणाः स्तुतिभिर्दिव्यरूपाभिस्तुष्टुर्मधुसूदनं तमोद्धतं रावणमग्रतेजसं प्रवृद्धदर्पं त्रिदशेश्वरद्विषं विरावणं साधु तपस्विकण्टकं तपस्विनामुद्धरतं भयावहं तमेव हत्वा सबलं सबान्धवं विरावणं रावणमुग्रपौरुषं स्वर्लोकमागच्छ गतज्वरश्चिरं सुरेन्द्रगुप्तं गतदोषकल्मषं तमेव हत्वा सबलं सबान्धवं विरावणं रावणमुग्रपौरुषं स्वर्लोकमागच्छ गतज्वरश्चिरं सुरेन्द्रगुप्तं गतदोषकल्मषम् तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे रावणवधोपाय नाम 15 सर्गः अथ 16 सर्गः पायसोत्पत्तिः ततो नारायणो विष्णुर्नियुक्तः सुरसत्तमैः जानन्नपि सुरानेवं श्लक्ष्णं वचनमब्रवीत् उपायः को वधेतस्या राक्षसाधिपतेः सुराः यमहं तं समास्थाय निहन्यामृषिकण्टकम् एवमुक्ताः सुराः सर्वे प्रद्योजुर्विष्णुमव्ययं मानुषं रूपमास्थाय रावणं जहि संयुगे सहितेऽपि तपस्तीव्रं दीर्घकालमरिन्दमा येन तुष्टो भवद्ब्रह्मा लोककृल्लोकपूर्वजः सन्तुष्टः प्रददौ तस्मै राक्षसाय वरं प्रभुः नानाविधेभ्यो भूतेभ्यो भयं नान्यत्र मानुषात् अवज्ञातः पुरा तेन वरदाने हि मानवाः एवं पितामहः तस्माद्वरं प्राप्य स गर्वितः उत्सादयति लोकां स्त्रीश्चाप्यापकर्षति तस्मात् तस्य वधो दृष्टो मानुषेभ्यः परन्तप इत्येतद्वचनं श्रुत्वा सुराणां विष्णुरात्मवान् पितरं रोचयामासा तदा दशरथं नृपं स चाप्यपुत्रो नृपतिस्तस्मिन् काले महाद्युतिः अयजत्पुत्र्यामिष्ठं पुत्रेप्सुरसिसूदनः सकृत्वा निश्चयं विष्णो रामन्त्य च पितामहम् अन्तर्धानं गतो देवैः पूज्यमानो महर्षिभिः ततो वै यजमानस्यापावकातदुलप्रभं प्रादुर्भूतं महद्भूतं महावीर्यं महाबलं कृष्णं रक्ताम्बरधरं रक्तास्यं दुन्दुभिस्वनं स्निग्धहर्यक्षतनुजं प्रवरमूर्धजं शुभलक्षणसम्पन्नं दिव्याभरणभूषितं शैलशृङ्गासमुत्सेधं दृप्तशार्दूलविक्रमम् शुभलक्षणसम्पन्नं दिव्याभरणभूषितं शैलशृङ्गासमुत्सेधं दृप्तशार्दूलविक्रमम् दिवाकरसमाकारं दीप्तानलशिखोपमं तप्तजाम्बूनदमयीं राजतान्तपरीक्षदां विदिव्या पायससम्पूर्णां पात्रीं पत्नीमिव प्रियां प्रगृह्या विपुलां दोर्भ्यां स्वयं वायामयीमिव समवेक्षाब्रवीद्वाक्यम् इदं दशरथं नृपं प्रजापत्यं नरं विद्धि मामीहाभ्यागतं नृप ततः परं तदा राजा प्रत्युवाचाकृताञ्जलिः भगवन् स्वागतं तेस्तु किमहं करवाणि ते अथो पुनरिदं वाक्यं प्राजापत्यो नरोऽब्रवीत् राजन्नर्चयता देवानद्य प्राप्तमिदं त्वया इदं तु नृपशार्दूलापायसं देवनिर्मितं प्रजाकरं गृहाणत्वं धन्यमारोग्यवर्धनं भार्याणामनुरूपाणाम् अश्नितेति प्रयच्छ वै तासु त्वं प्राप्स्यते पुत्रान् यदर्थं यजसे नृप तथेति नृपतिः प्रीतः शिरस प्रतिगृह्यतां
पात्रीं देवान्नसम्पूर्णां देवदत्तां हिरण्मयीम् अभिवाद्य च तद्भूतम् अद्भुतं प्रियदर्शनं मुदा परमया युक्तश्चकाराभिप्रदक्षिणं ततो दशरथः प्राप्य पायसं देवनिर्मितं बभूव परमप्रीतः प्राप्य वित्तमिवाधनः ततस्तद्भुतप्रख्यं भूतं परमभास्वरं संवर्तयित्वा तत्कर्मा तत्रैवान्तरधीयत हर्षरश्मिभिरुद्योतं तस्यान्तःपुरमाबभौ सोऽन्तःपुरं प्रविश्यैव कौसल्यामिदमब्रवीत् पायसं प्रतिगृह्णीष्व पुत्रीयामिदमात्मनः कौसल्यायै नरपतिः पायसार्धं ददौ तदा अर्धार्धं ददौ चापि सुमित्रायै नराधिपः कैकेय्यै चावशिष्टार्थं ददौ पुत्रार्थकारणात् प्रददौ चावशिष्टार्थं पायसस्य मृतोपमम् अनुचिन्त्या सुमित्रायै पुनरेव महीपतिः एवं तासां ददौ राजा भार्याणां पायसं पृथक् तास्त्वेतत् पायसं प्राप्य नरेन्द्रस्योत्तमा स्त्रियः सम्मानं मुनिरे सर्वाः प्रहर्षोदितचेतसः ततस्तुतः प्राश्च तदुत्तमस्त्रियो महीपतेरुत्तमपायसं पृथक् हुताशनादित्यसमानतेजसो चिरेण गर्भान् प्रतिपेदिरे तदा ततस्तु राजा प्रसमीक्ष्यता स्त्रियः प्ररूढगर्भः प्रतिलब्धमानसः बभूव हृष्टस्त्रिदेव यथा हरिः सुरेन्द्रसिद्धर्षिगणाभिपूजितः ततस्तु राजा प्रसमीक्ष्यता स्त्रियः प्ररूढगर्भः प्रतिलब्धमानसः बभूव हृष्टस्त्रिदेव यथा हरिः सुरेन्द्रसिद्धर्षिगणाभिपूजितः। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे पायसोत्पत्ति नाम षोडशः सर्गः। अथ सप्तदशः सर्गः वृक्षवानरोत्पत्तिः। पुत्रत्वं तु गते विष्णो राज्ञस्तस्य महात्मनः उवाच देवताः सर्वाः स्वयंभूर्भगवानिदं सत्यसन्धस्य वीरस्य सर्वेषां नो हितैषिणः विष्णो सहायान् बलिनः सृजध्वं कामरूपिणः मायाविदश्च शूरांशा वायुवेगसमाञ्चवे नयज्ञान् बुद्धिसम्पन्नान् विष्णुतुल्यपराक्रमान् असंहार्यानुपायज्ञान् सिंहसंहननान्वितान् सर्वास्त्रगुणसम्पन्नान् अमृतप्राशनान्निव अप्सरसु च मुख्यासु गन्धर्वीणां तनूषु च किन्नरीणां च गात्रेषु वानरीणां तनूषु च यक्षपन्नगकन्यासु ऋषिविद्याधरीषु च सुरजध्वं हरिरूपेण पुत्रां स्तुल्यपराक्रमान् पूर्वमेव मया सृष्टो जाम्बूवान् वृक्षपुङ्गवः जृम्भमाणस्य सहसा मम वक्त्रादजायत ते तथोक्ता भगवता तत्प्रतिश्रुत्य शासनं जनयामासुरेवं ते पुत्रान् वानररूपिणः ऋषयश्च महात्मानः सिद्धविद्याधरोरुगाः चारणाश्चासुतान् वीरान् ससृजुर्वनचारिणः वानरेन्द्रं महेन्द्राभाविन्द्रो वलिनमात्मजं सुग्रीवं जनयामासा परांवरः बृहस्पतिस्त्वजनयात्तारं नाम महाहरिं सर्ववानरमुख्यानां बुद्धिमन्तमनुत्तमं धनदस्य धृतः श्रीमान् वानरो गन्धमादनः विश्वकर्मा त्वजयन्नलं नाम महाहरिं पावकस्य सुतः श्रीमान् नीलोऽग्निसदृशो प्रभः तेजसा यशसा वीर्यादत्य